इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि झाः। आदौ मुख्याः वार्ताः। राष्ट्रपतिः द्रौपदी मुर्मू अद्य उत्तर ओडिसा राज्ये विभिन्नानां परियोजनानां शिलान्यासं विहितवती। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तं यत् सर्वकारः अशेषे हि देशे सम्पर्कं वर्धयितुं प्रतिबद्धः अस्ति। भारतं स्वनागरिकान् पश्चिम एशिया देशस्य विद्यमानानां स्थितिं दृष्ट्वा अग्रिमसूचनापर्यन्तं सीरिया देशं प्रति यात्रां न कर्तुम् उपादिशत्। हॉकी क्रीडायां कनिष्ठ महिला एशिया चषक स्पर्धा अद्यारभ्य ओमान देशस्य मस्कटेति नगरे समारभते। अपि च श्वः दुबई नगरे पुरुषाणाम् अंडर-19 इति 19 वर्षाभ्यन्तर एशिया चषक एकदिवसीय क्रिकेट क्रीडायाः निर्णायक द्वन्द्वे भारतं बांग्लादेशं सम्मुखीकरिष्यति। अथ वार्ताः विशदीकृत्य। राष्ट्रपतिः द्रौपदी मुर्मू अद्य उत्तर ओडिसा राज्ये केन्दुझार मयूरभंज जनपदौ योजयन्तः 94,200 कोटि रूप्यकाणां त्रयाणां रेल परियोजनानां सहितं विभिन्नानां परियोजनानां शिलान्यासं विहितवती। तया जनजातीय अनुसंधान विकास केन्द्रस्य 14 मन्दिराणां 25 कोटि रूप्यकाणां शताधिकशय्यायुक्तस्य चिकित्सालयस्य स्वगृहमण्डलस्य मयूरभंज नगरस्य रायरंगपुर नगरे दण्ड बोस विमानपत्तनस्य उन्नतीकरणस्य विकास परियोजनायाः अपि आरम्भः अकारि। बंग्रीपोसीतः गोरुमहिसानी पर्यन्तं बादाम पहाड़तः केन्दुझारगढ़ पर्यन्तं बुडमारातः चाकुलिया पर्यन्तं च नूतनाः रेलमार्गाः सन्ति। नूतनाः रेलमार्गाः सम्पर्कम् अविरतं वर्धयेयुः, आर्थिक वृद्धिं प्रोत्साहयेयुः, अस्मिन् प्रदेशे जीवनस्तरं च वर्धयेयुः इति अपेक्षा अस्ति। प्रधानमन्त्री नरेन्द्र मोदी वर्यस्य अध्यक्षतायाम् आर्थिक कार्य मन्त्री सभा समित्या सद्यः एव रेल परियोजनानाम् अनुमोदनं कृतम्। ओडिसा राज्यस्य मुख्यमन्त्री मोहन चरण माझी, केन्द्रीय रेल मन्त्री अश्विनी वैष्णव, केन्द्रीय जनजातीय कार्यमन्त्री जीउल ओरम इत्येते अस्मिन् शिलान्यास समारोहे उपस्थिताः आसन्। मंगलवासरतः स्वगृहस्य ओडिसा राज्यस्य 5 दिवसीया यात्रायां स्थिता राष्ट्रपतिः अद्य अपराह्णे देहली नगरं प्रत्यागतवती। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रोक्तं यत् सर्वकारः अशेषे हि देशे सम्पर्कं वर्धयितुं प्रतिबद्धः अस्ति। सामाजिक अन्तर्जालीय पटले सः अवोचत् यत् दिल्ली मेट्रो इत्यस्य 4th चरणस्य अन्तर्गतस्य रिठाला कुण्डली मार्गस्य अनुमोदनेन दिल्ली हरियाणा नगरयोः यात्रा सुकरं भविष्यति इति। श्वः मन्त्रिमण्डलेन दिल्ली मेट्रो 4th चरण परियोजनायाः अन्तर्गतं मार्गस्य अनुमोदनं कृतम्, यत् आगामिषु 4 वर्षेषु पूर्णतां यास्यति। पूर्वं मन्त्रिमण्डलस्य निर्णयानां विषये प्रसारमाध्यमेन सम्बोधयन् केन्द्रीय मन्त्रिणा अश्विनी वैष्णवेन ह्यः प्रोक्तं यत् नगरीय यात्रिकाणां कृते मेट्रो यानस्य द्रुतः विस्तारः आवश्यकः अस्ति, यतः एतत् यात्रायाः सुविधाजनकं साधनम् अस्ति इति। सम्पूर्णे देशे 85 नूतनानि केन्द्रीय विद्यालयानि उद्घाटयितुं मन्त्रिमण्डलस्य निर्णयस्य प्रशंसां कुर्वन् प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् विद्यालयी शिक्षां यथा सम्भवं सुलभं कर्तुं सर्वकारेण अयं महत्वपूर्णः निर्णयः विहितः। सः प्रतिपादितवान् यत् यद्यपि अनेन कार्येण बहुसंख्यकाः छात्राः उपकृताः भविष्यन्ति, तथापि अनेन नैके वृत्त्यवसराः अपि कल्प्यन्ते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारतं स्वनागरिकान् पश्चिम एशिया देशस्य विद्यमानानां स्थितिं दृष्ट्वा अग्रिमसूचनापर्यन्तं सीरिया देशं प्रति यात्रां न कर्तुम् उपादिशत्।
एकस्मिन् परामर्शे विदेश मन्त्रालयेन वर्तमानकाले सीरिया देशे स्थितेभ्यः भारतीयान् अद्यतन विवरणार्थं दमास्कस् नगरस्य भारतीय दूतावासेन सह सम्पर्कं स्थापयितुं सूचितम्। दूतावासस्य आपत्कालीन सहायिका संख्या 963993385973 अस्ति तथा च ईमेल आईडी damasusi@mea.gov.in अस्ति। ये निर्गन्तुं शक्नुवन्ति तेभ्यः प्रारम्भिकेषु उपलभ्यमानेषु वाणिज्य विमानयानैः निर्गन्तुं सूचितमस्ति। अन्ये स्वसुरक्षायाः विषये अत्यन्तं सावधानम् आचरन्तु, स्वचालनं न्यूनातिन्यूनं परिमितं कुर्युः इति सर्वे प्रार्थिताः सन्ति। रक्षामन्त्री राजनाथ सिंहः अद्य सशस्त्र सैन्य ध्वज दिवसस्य अवसरे भारतीय सशस्त्र सैन्यानां साहसं, शौर्यं, धैर्यं, त्यागं च नमस्कृतवान्। श्री सिंहः स्वीय सन्देशे उक्तवान् यत् सशस्त्र सेनायाः ध्वज दिवसः भारतीय सशस्त्र सैनिकानां साहसं, योगदानं च स्मर्तुं दिवसः अस्ति। यह दिन हमारे वीर जवानों और पूर्व सैनिकों के अदम्य साहस, त्याग और समर्पण को रिकॉग्नाइज करने का अवसर है। हमारी आर्म्ड फोर्सेस हमारे लिए एक मजबूत सुरक्षा कवच हैं, जो हर परिस्थिति में हमें प्रोटेक्ट करने के लिए तत्पर रहती हैं। हमारी सेनाएं न केवल बाहरी आक्रमणों से बल्कि प्राकृतिक आपदा का समय भी हमारी सुरक्षा के लिए तैयार रहती हैं। उनका त्याग और अनुशासन प्रत्येक देशवासी के लिए प्रेरणा का स्रोत है। 49-1990 राष्ट्रस्य वीरभटानां सम्माने सशस्त्र सैन्य ध्वज दिवसः इति दिसम्बर मासस्य 7 दिनाङ्के आचर्यते। सुशासन सप्ताहस्य कालावधौ दिसम्बर मासस्य 19 दिनाङ्के प्रशासन गांव की ओर इति राष्ट्रव्यापी अभियानस्य आरम्भः भविष्यति। कार्यक्रमः दिसम्बर मासस्य 24 दिनाङ्कपर्यन्तं भविष्यति, यस्मिन् देशस्य सर्वेषु मण्डलेषु कार्यक्रमाः सम्मिलिताः भविष्यन्ति। अस्मिन् अभियाने 700तोऽप्यधिकाः मण्डल समाहर्ताः भागं ग्रहीष्यन्ति। अधिकारिणः उपमण्डलानां पञ्चायत समिति मुख्यालयानां च भ्रमणं करिष्यन्ति। एतत् तृतीयं वारमस्ति यत् सर्वकारः स्वात् मण्डल स्तरे जनसमाह्वानानां निवारणार्थं सेवा प्रदाने च परिष्काराय राष्ट्रियम् अभियानम् आयोजयिष्यति। प्रशासनं गांव की ओर अभियान इत्यनेन सुशासनार्थं राष्ट्रिय आन्दोलनस्य निर्माणं भविष्यति इति भावी समाजं प्रेरयिष्यति। वित्तमन्त्री निर्मला सीतारामन् अद्य नवदेहली नगरे आगामी केन्द्रीय आय व्ययस्य विषये विविध कृषक संघैः, प्रमुख कृषि अर्थशास्त्रज्ञैः च सह द्वितीय आय व्यय पूर्व परामर्शस्य आध्यक्षम् आवहत्। सभायां वित्त राज्यमन्त्री पंकज चौधरी, वित्त सचिवः DAPAM इत्यस्य सचिवः, आर्थिक कार्य विभागस्य सचिवः च उपस्थिताः आसन्। हॉकी क्रीडायां कनिष्ठ महिला एशिया चषक स्पर्धा अद्यारभ्य ओमान देशस्य मस्कटेति नगरे समारभते। अस्यां स्पर्धायां 10 दलानि प्रातिभाग्यं कुर्वन्ति। स्पर्धेयं अग्रिमवर्षे चिलीदेशे सम्भावितस्य FIH कनिष्ठ विश्व चषक स्पर्धायै पात्रता विधायिकेति अस्ति। प्रथम ए वर्गे भारतीय दलस्य सामुख्यं कोरिया, जापान, चीन, ताइपे, हांगकांग, श्रीलंकेति देशैः सह भविष्यति। श्वः दुबई नगरे पुरुषाणाम् अंडर-19 इति 19 वर्षाभ्यन्तर एशिया चषक एकदिवसीय क्रिकेट क्रीडायाः निर्णायक द्वन्द्वे भारतं बांग्लादेश दलं सम्मुखीकरिष्यति। क्रीडायाः आरम्भः भारतीय समयानुसारं 10:30 वादने भविष्यति। अवधेयं वर्तते यत् बांग्लादेशः 23-2000 तमे वर्षे अंडर-19 इति एशिया चषक क्रीडायाः निर्णायक द्वन्द्वे UAE दलं पराजय्य गतवर्षस्य विजेता अस्ति इति वार्ताः।